उदयरविसहस्रद्योतितं रूक्षवीक्षं प्रलयजलधिनादं कल्पकृद्वह्निवक्त्रम् सुरपतिरिपुवक्षच्छेदरक्तोक्षिताङ्गं प्रणतभयहरं तं नारसिंहं नतोऽस्मि। प्रलयरविकराळाकाररुक्चक्रवाणं विरलयदुरुरोचिरोचिता शान्तराळ प्रतिभयतमकोपात्युत्कटोच्चाट्टहासिन् दह दह नरसिंहासह्यवीर्याहितं मे। सरसरभसपादापात भाराभिराव प्रचकितचलसप्तद्वन्द्वलोकस्तुतस्त्वं रिपुरुधिरनिषेकेणेव शोणाङ्घ्रिशालिन् दह दह नरसिंहासह्यवीर्याहितं मे। तव घन घन घोषो घोरमाघ्राय जङ्घा परिघमलघुमूरुव्याजतेजो गिरिं च घनविघटितमागाद् दैत्यजङ्घालसङ्घो दह दह नरसिंहासह्यवीर्याहितं मे। कटकि कटकराजद्धाटकाग्र्यस्थलाभा प्रकटपटतटित्ते सत्कटिस्थातिपट्वी कटुककटुकदुष्टाटोपदृष्टिप्रमुष्टौ दह दह नरसिंहासह्यवीर्याहितं मे। प्रखरनखरवज्रोत्खातरुक्षारिवक्षः शिखरि शिखररक्तैरक्तसन्देहदेह सुवलिभशुभकुक्षे भद्रगम्भीरनाभे दह दह नरसिंहासह्यवीर्याहितं मे। स्फुरयति तव साक्षात् सैव नक्षत्रमाला क्षपितदिति च वक्षो व्याप्तनक्षत्रमार्गम् अरिदरधरजान्वासक्तहस्तद्वयाहो दह दह नरसिंहासह्यवीर्याहितं मे। कटुविकटसटौघोद्घट्टनात् भ्रष्टभूयो घनपटलविशालाकाश लब्धावकाशम् करपरिघविमर्दप्रोद्यमं ध्यायतस्ते दह दह नरसिंहासह्यवीर्याहितं मे। हठलुठदलघिष्ठोत्कण्ठदष्टोष्ठविद्युत् सटषटकठिनोरः पीठभित् सुष्ठुनिष्ठा पठति नु तव कण्ठाधिष्ठ घोरान्त्रमाला दह दह नरसिंहासह्यवीर्याहितं मे। हृतबहुमिहिराभासह्यसंहाररंहो उतवह बहुहेति ह्रेपिकानन्तहेति अहितविहितमोहं संवहन् संहमास्यं दह दह नरसिंहासह्यवीर्याहितं मे। गुरु गुरु गिरिराजत् कन्दरान्तर्गते वा दिनमणिमणिशृङ्गे वान्तवह्निप्रदीप्ते दधदति कटुदंष्ट्रे भीषणो जिह्ववक्त्रे दह दह नरसिंहासह्यवीर्याहितं मे। अधरितविबुधाब्धिध्यानधैर्यं विदीध्यद्विविधविबुधधीश्रद्धापितेन्द्रारिनाशम् विदधदति कटाहोद्घट्टने धाट्टहासम् दह दह नरसिंहासह्यवीर्याहितं मे। त्रिभुवनतृणमात्रत्राणतृष्णं तु नेत्रत्रयमतिलघितार्चिर्विष्टपाविष्टपादम् नवतररविताम्रं धारयन् रूक्षवीक्षम् दह दह नरसिंहासह्यवीर्याहितं मे। भ्रमदभिभव भूभृत् भूरि भूभारसद्भिद्भिदनव विभव भ्रू विभ्रमादभ्रशुभ्र ऋभुभव भयभेत्तर्भासि भो भो विभोभिः दह दह नरसिंहासह्यवीर्याहितं मे। श्रवणखचितचञ्चत्कुण्डलोच्चण्डगण्ड भ्रुकुटिकटुललाट श्रेष्ठनासारुणोष्ट वरदसुरदराजत्केसरोत्सारितारे दह दह नरसिंहासह्यवीर्याहितं मे। प्रविकचकचराजद्रत्नकुटीरशालिन् गलगतगलदुस्रोदाररत्नाङ्गदाढ्य कनककटककाञ्ची सिञ्जिनी मुद्रिकावन् दह दह नरसिंहासह्यवीर्याहितं मे। अरिदरमसिखेटौ बाणचापे गदां सन्मुसलमपि दधानः पाशव्रियाङ्कुशौ च करयुगलधृतान्त्रस्रग् विभिन्नारिवक्षो दह दह नरसिंहासह्यवीर्याहितं मे। चट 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 दूरं मोहय भ्रामयारीन् कडि कडि कडिकायं ज्वारय स्फोटयस्व जहि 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 वेगं शात्रवं सानुबन्धं दह दह नरसिंहासह्यवीर्याहितं मे। विधिभव विबुधेश भ्रामकाग्निस्फुलिङ्ग प्रसवि विकटदंष्ट्रोज्जिह्ववक्त्रत्रिनेत्र कलकल कलकामं पाहि मां ते सुभक्तम् दह दह नरसिंहासह्यवीर्याहितं मे। कुरु कुरु करुणां तां साङ्कुरां दैत्यपोते दिश दिश विशदां मे शाश्वतीं देव दृष्टिं। जय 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 मूर्तेनार्तजेतव्यपक्षं दह दह नरसिंहासह्यवीर्याहितं मे। स्तुतिरियमहितघ्नी सेविता नारसिंही तनुरिव परिशान्ता मालिनी साभितोलम् तदखिल गुरुमाग्र्य श्रीधरूपालसद्भिः सुनियमनय कृत्यैः सद्गणैर्नित्ययुक्ता। लिकुचतिलकसूनुः सद्धितार्थानुसारी नरहरिनुतिमेतां शत्रुसंहारहेतुम् अकृतसकलपापध्वंसिनीं यः पठेत्तां व्रजति नृहरिलोकं कामलोभाद्यसक्तः।